त्रयस्त्रिंशत् दशकं 33 गौतमकथा। शक्रः पुरा जीवगणस्य कर्मदोषात् समाः 15 क्षमायाम्। वृष्टिन्न चक्रे धरणी च शुष्क वापी तडागादि जलाशयासीत्। सस्यानि शुष्कानि खगान् मृगांश्च भुक्त्वाप्यतृप्ताः क्षुधया तृषा च निपीडिता मर्त्यशवानि चाहो मर्त्या अनिष्टान्यपि भुञ्जते स्म। क्षुधादिता सर्वजना महापद्विमुक्तिकामा मिलिता कदाचित् तपोधनं गौतममेत्य भक्त्या पृष्ठमुनिं स्वागमहेतुमूचुः। विज्ञाय सर्वं मुनिराट् कृपालुः सम्पूज्य गायत्र्यभिधां शिवे त्वां प्रसाद्य दृष्ट्वा च तवैव हस्तात् लेभे नवं कामदपात्रमेकम्। दुकूलसौवर्णविभूषणान् वस्त्रादिगावो महिषादयश्च यद्यजनैरीप्सितमाशु तत्तत् तत्पात्रतो देवी समुद्बभूव। रोगो न दैन्यन्न भयन्न चैव जनामिथो मोदकरा बभूवुः। ते गौतमस्योग्रतपः प्रभावम् उच्चैर्जगुस्तां करुणार्द्रतां च। एवं समाद्वादश तत्र सर्वे निन्युः कदाचिन्मिलितेषु तेषु। श्रीनारदो देवी शशीव गायत्री आश्चर्यशक्तिं प्रगृह्णन्नवाप। सपूजितस्तत्र निषन्न उच्चैः निवेद्यतां गौतमकीर्तिलक्ष्मीं सभासु शक्रादिसुरैः प्रगीतां जगाम सन्तो जघृषुः कृतज्ञाः। काले धरां वृष्टिसमृद्धसस्यां दृष्ट्वा जना गौतममानमन्तः। आपृच्छयते सज्जनसङ्गपूता मुदा जवात् स्वस्वगृहाणि जग्मुः। दुःखानि मे सन्तु यतो मनो मे प्रतप्तसङ्घट्टितहेमशोभि। विशुद्धमस्तु त्वयि बद्धरागो भवानि ते देवी नमोऽस्तु भूयः। ॐ श्रीमात्रे नमः।